हर हर नमः सोमाय च रुद्राय च नमः स्ताम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च हनीयसे च नमः श्रुतिश्रुतं गर्तसतं युवानं मृगन्न भीममुपहन्तुमुग्रौ मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मिन् निवपन्तु सेनाः परिणो रुद्रश्च हेतिर्वृक्तु परित्वेषश्च दुर्मतिरगायोः अवस्थिरामगवद्भ्यस्तनश्वमेढस्तोकाय तनयाय मृडय मेढुष्टम शिवतमः शिवो नः सुमना भव परमे वृक्ष आयुधं निधाय कृत्तिं वसान आचर पिनाकं बिभ्रदागैः विकृतविलो इत नमस्ते अस्तु भगवः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुक